श्रीगुरुभ्यो नमः। हरिः ओम्। नेत्रादन्यः केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मत्सोदराय नमः, त्रिविक्रमाय नमः, वामनाय नमः, त्रिधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, शङ्कर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, ज्योक्षिताय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। उत्तिष्ठन्तपदविशाचाः एते बालकाः एतेषां विरोचना ब्रह्मक्रमसमर्पयेत्। ॐ भूः ॐ भुवः ॐ स्वाहा ॐ महः ॐ जनाः ॐ तपः ॐ सत्यं मनुसूरदेयं भर्गो धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसमृतं ब्रह्माभोगोऽसुरं श्रीभगवदाज्ञया भगवत्प्रीत्यर्थं शुभे शोभने तृतीयमुहूर्ते श्रीमहाविष्णुराज्ञया वर्तमानस्याद्य ब्रह्मणः तृतीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानस्य प्लवनासंवत्सरे शुभपक्षे शुभतिथौ शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषनिष्ठायाम् अस्यां शुभतिथौ अस्य यजमानस्य गोत्रस्य नाम्नस्य गौतमस्गोत्रस्य भोगी भुजङ्गमणिरामाचरणान्यस्य मणिरामाचरणान्यस्य लक्ष्मीनरसिंहानाम्न्यस्य गोपालाचरणान्यस्य सत्यवतीनाम्न्यस्य यामिनीनाम्न्यस्य धाविनीनाम्न्यस्य सहकुटुम्बानां गौतमस्गोत्रस्य कृष्णमाचरणान्यस्य सत्यवतीनाम्न्यस्य ऐश्वर्यानाम्न्यस्य साईहेमन्तान्यस्य सहकुटुम्बानां ब्रह्मऋषिगोत्रस्य अमरदीपनाम्न्यस्य कल्याणीनाम्न्यस्य अच्युतलक्ष्मीनाम्न्यस्य ऋतिकानाम्न्यस्य सहकुटुम्बानां जनार्दनगोत्रस्य अशोकचरणाम्न्यस्य लक्ष्मीकल्याणीनाम्न्यस्य अशोकचरणाम्न्यस्य लक्ष्मीबायनाम्न्यस्य सन्तोषकुमारनाम्न्यस्य नवज्योतिनाम्न्यस्य कार्तिकेयनाम्न्यस्य भानुप्रियानाम्न्यस्य स्वातिनाम्न्यस्य सहकुटुम्बानाम् उपनयनगोत्रस्य अशोकयादवनाम्न्यस्य रूपायणाम्न्यस्य कौशिकनाम्न्यस्य तोरणनाम्न्यस्य सहकुटुम्बानां सुवर्णगोत्रस्य चन्द्रमूर्तिनाम्न्यस्य वैशालिनाम्न्यस्य सहकुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणारेड्डिनाम्न्यस्य श्रीदेवीनाम्न्यस्य साई मनस्विनाम्न्यस्य साई मनोजनानाम्न्यस्य सहकुटुम्बानां चिरसालगोत्रस्य नारायणाम्न्यस्य अन्नपूर्णानाम्न्यस्य शशाङ्कसायिनाम्न्यस्य कृष्णासायिनाम्न्यस्य सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डिनाम्न्यस्य उमानाम्न्यस्य साई प्रीतं रेड्डिनाम्न्यस्य सहकुटुम्बानां इरिगनोलगोत्रस्य शरच्चन्द्रारेड्डिनाम्न्यस्य सुप्रियानाम्न्यस्य भगवान् रेड्डिनाम्न्यस्य शोभानाम्न्यस्य सहकुटुम्बानां कुर्धनालगोत्रस्य हर्षवर्धनरेड्डिनाम्न्यस्य महेशानाम्न्यस्य नरसिंहारेड्डिनाम्न्यस्य इन्दुमतिनाम्न्यस्य सहकुटुम्बानां साङ्ख्यगोत्रस्य श्रीशरणाम्न्यस्य विजयलक्ष्मीनाम्न्यस्य श्रीकान्तान्यस्य अनुषानाम्न्यस्य वर्धिकानाम्न्यस्य श्रीनाथनाम्न्यस्य स्रवन्तिनाम्न्यस्य सहस्राम्न्यस्य सहकुटुम्बानां कश्यपगोत्रस्य मुकेशेजिनाम्न्यस्य सोनीनाम्न्यस्य विकासनाम्न्यस्य अभिषेकनाम्न्यस्य सहकुटुम्बानां चर्मणगोत्रस्य महिपालरेड्डिनाम्न्यस्य मन्दिरनाम्न्यस्य यशवन्त रेड्डिनाम्न्यस्य कवितानाम्न्यस्य सहकुटुम्बानां सौरसेनगोत्रस्य मनोचार्यनाम्न्यस्य सुजातानाम्न्यस्य कृष्णानाम्न्यस्य बालाजी वेङ्कटनाम्न्यस्य सहकुटुम्बानां धाराजगोत्रस्य वेङ्कटरमणानाम्न्यस्य लक्ष्मीनां सहकुटुम्बानां उपवासगोत्रस्य वंशीकृष्णानाम्न्यस्य हिमजानाम्न्यस्य सहकुटुम्बानां वैद्युतमहर्षिगोत्रस्य विजयकुमारनाम्न्यस्य कल्याणानाम्न्यस्य विष्णुवर्णिकानाम्न्यस्य युवन् सहकुटुम्बानां विभूषणगोत्रस्य विकासनाम्न्यस्य पावनीनाम्न्यस्य लक्ष्मीश्रीनाम्न्यस्य वैभवनाम्न्यस्य सहकुटुम्बानां मिगुलपालगोत्रस्य मल्लेशनाम्न्यस्य नागमणिनाम्न्यस्य परमेश्वरनाम्न्यस्य साहित्यानाम्न्यस्य माधवनाम्न्यस्य सहकुटुम्बानां विपल्लगोत्रस्य नागवेङ्कटसञ्जीवनाम्न्यस्य मौलिकानाम्न्यस्य ज्ञाननिधिरामनाम्न्यस्य वेङ्कटरामनाम्न्यस्य श्रावणानाम्न्यस्य सहकुटुम्बानां पैडिपालगोत्रस्य बाबूराणाम्न्यस्य शिवकुमारनाम्न्यस्य कृष्णकिरणाम्न्यस्य विनय कार्तिकानाम्न्यस्य दिव्यमालिनाम्न्यस्य कियानाम्न्यस्य रोहितानाम्न्यस्य सहकुटुम्बानां उपरिषद्गोत्रस्य विकासनाम्न्यस्य पवनीनाम्न्यस्य लक्ष्मीशरणस्य वैभवानां सहकुटुम्बानां मिगुलोपालगोत्रस्य। सहकुटुम्बानां पशुपतिलोकस्य सत्यनारायण शिल्पकलानान्दिस्य नवीन कुमार सुनीतानान्दिस्य सहर्षान्दिस्य लक्ष्मीनान्दिस्य सहकुटुम्बानां यालकुलगोत्रस्य मोहन रेड्डी वारिणान्दिस्य ऋषिकेश रेड्डी सहकुटुम्बानां चरगणोलगोत्रस्य वेणुगोपाल रेड्डी उमा देवी हर्षवर्धन रेड्डी हरिवर्धन रेड्डी सहकुटुम्बानां पशुपतिलोकस्य शिवप्रसादान्दिस्य स्वातीनान्दिस्य सौर्य तेजानान्दिस्य सुब्बारानन्द वेङ्कटरमणानन्दस्य सहकुटुम्बानां भरद्वाजगोत्रस्य फणिरानन्दस्य शेषुनन्दस्य वेङ्कट श्रीकान्तनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौडनन्दस्य हरिधरानन्दस्य शशिधरगौडनन्दस्य सतीशगौडस्य सुचरितानन्दस्य आदित्यगौडनन्दस्य कृतिकानन्दस्य विनयकुमारगौडनन्दस्य अवन्तिकानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य राधिकानन्दस्य सौम्यानन्दस्य विजयसाईगौडनन्दस्य श्राव्यानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषण गौडनन्दस्य स्वरूपिणानन्दस्य साहित्यगौडनन्दस्य सङ्गीतानन्दस्य सहकुटुम्बानां जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनान्दस्य अरुणानन्दस्य फल्गुनीनान्दस्य सहकुटुम्बानां रामानुजगोत्रस्य सन्दीपनान्दस्य श्रावणीनान्दस्य श्रेयांसायनान्दस्य सहकुटुम्बानां पशुपतिब्रह्मर्षिगोत्रस्य नागराजनन्दस्य श्रीवर्धनन्दस्य शिवकुमारनन्दस्य आकाङ्क्षनन्दस्य सहकुटुम्बानां वेदनगौडगोत्रस्य ईश्वरानन्दस्य सत्यवर्धनन्दस्य लोकेशनन्दस्य नन्दितानन्दस्य गुरुचरणानन्दस्य मिहिरानन्दस्य किशोरनन्दस्य सहकुटुम्बानां श्रीलतानन्दस्य निखिलानन्दस्य निकितानन्दस्य गान्धीनन्दस्य नितिकुमारनन्दस्य निधिश्रीनन्दस्य सहकुटुम्बानां मातृसोदरस्य सूर्यनारायणमूर्तिनन्दस्य करुणश्रीनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनन्दस्य सीतानन्दस्य ऋत्विकानन्दस्य साईरक्षितानन्दस्य सहकुटुम्बानां दक्षिणमहामणिगोत्रस्य शङ्करनन्दस्य लक्ष्मीदेवीनन्दस्य मनोहरनन्दस्य भानुतेजनन्दस्य मिहिरानन्दस्य गौतमानन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानन्दस्य सुवर्णस्य महिलानन्दस्य चरितानन्दस्य सहकुटुम्बानां भारतुलसगोत्रस्य साम्बशिव देवनन्दस्य शैलजानन्दस्य श्राव्यानन्दस्य श्रुतिनन्दस्य प्रभादेवनन्दस्य सहकुटुम्बानां वसिष्ठमहानिगोत्रस्य साई दिनेशानन्दस्य श्रावणीनन्दस्य श्रीहानन्दस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहन रेणुकानन्दस्य साई वृक्षानन्दस्य प्रीतिनन्दस्य सहकुटुम्बानां छन्दकुलगोत्रस्य सन्तोषकुमारनन्दस्य रजितानन्दस्य वेङ्कटरमानन्दस्य सहकुटुम्बानां गौतमसूत्रस्य पट्टाभि रामाचरणनन्दस्य माधवनन्दस्य सहकुटुम्बानां भार्गवसूत्रस्य रञ्जितनन्दस्य रामायणस्य सहकुटुम्बानां आत्रेयसगोत्रस्य एयं वंशधरस्य एयं वंशधरस्य लक्ष्मीदिगन्तस्य लक्ष्मीप्रख्यानन्दस्य सहकुटुम्बानां तिरुवरोलगोत्रस्य राघवेन्द्रनन्दस्य सुभाषनन्दस्य निहारिकानन्दस्य कार्तिकानन्दस्य रामसुब्बानन्दस्य नागलक्ष्मणस्य सहकुटुम्बानां कश्यपसोदरस्य अनुजनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां कश्यपसोदरस्य प्रवीणकुमारनन्दस्य उमानन्दस्य ऋत्विकानन्दस्य मानसनन्दस्य सहकुटुम्बानां मुख्यमेघगोत्रस्य सरोजीबानन्दस्य भाग्यानन्दस्य श्रीनिवासनन्दस्य कवितानन्दस्य सिद्धार्थनन्दस्य सहस्रानन्दस्य सहकुटुम्बानां सोमराजगोत्रस्य इन्दिरादेवनन्दस्य मोहन शिवकुमारनन्दस्य श्रुतिनन्दस्य अभिषेकनन्दस्य सहकुटुम्बानां पुलिगोत्रस्य राजेन्द्रनन्दस्य निर्मलानन्दस्य नितीशनन्दस्य प्रेणेशनन्दस्य सहकुटुम्बानां कोसलगोत्रस्य अभिषेकनन्दस्य रेणुकानन्दस्य अभिप्रीनन्दस्य रेयांशनन्दस्य सहकुटुम्बानां भारद्वाजगोत्रस्य तत्पुषानन्दस्य उमानन्दस्य विनायकनन्दस्य सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारनन्दस्य शारदानन्दस्य हरीशनन्दस्य विक्टोरियनन्दस्य दियानन्दस्य दिग्दानन्दस्य सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णनन्दस्य मञ्जुनन्दस्य निरोधनन्दस्य यशनन्दस्य महेशनन्दस्य देवांशनन्दस्य सहकुटुम्बानां दुर्गगोत्रस्य दयानन्दस्य वरलक्ष्मीनन्दस्य वाणीनन्दनन्दस्य नागराज यादवनन्दस्य सहकुटुम्बानां पूर्वमालगोत्रस्य रोशनन्दस्य इन्द्रनन्दस्य कितानन्दस्य निष्ठानन्दस्य सहकुटुम्बानां अन्नूलगोत्रस्य साईकृष्णनन्दस्य प्रदीपानन्दस्य चिन्मकानन्दनन्दस्य सहकुटुम्बानां भारतीगोत्रस्य रतन बालनन्दस्य संजय राणीनन्दस्य ऐश्वर्यनन्दस्य अजितानन्दस्य कार्तिकानन्दस्य सहकुटुम्बानां जमदग्निगोत्रस्य शङ्करनन्दस्य शोभानन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनन्दस्य रियानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयरामगौडनन्दस्य राणीनन्दस्य अरुणकुमारनन्दस्य निकितानन्दस्य हर्षवर्धनन्दस्य सहकुटुम्बानां चन्द्रपालगोत्रस्य हरिप्रसादरेड्डस्य ज्योतिनन्दस्य जितेन्द्रप्रसादरेड्डस्य विनीतप्रसादरेड्डस्य सहकुटुम्बानां परशुरामगोत्रस्य जयकुमारनन्दस्य लतादेवीनन्दस्य आरुद्रानन्दस्य हरियानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुभानन्दस्य काव्यानन्दस्य प्रणवीनन्दस्य यशस्विनन्दस्य सहकुटुम्बानां माणिक्यगोत्रस्य हनुमन्तनन्दस्य लक्ष्मीनन्दस्य भारतानन्दस्य स्वातीनन्दस्य लक्ष्मीनन्दस्य आदित्यनन्दस्य सहकुटुम्बानां मुद्रपालगोत्रस्य। सुधाकररेड्डिनांश सरोजनांश वंशीकृष्णनांश हरिविद्यानांश स्वरबेबीनांश मयूखानांश धाकुडमान टंगुडुरुभद्रस्य वरुणकुमाररेड्डिनांश सुष्मानांश तन्विहानांश मदनमोहनरेड्डिनांश भूलक्ष्मीनांश सहकुटुम्बानां परमेन्द्रस्य धनचक्रमाणांश राजेश्वरनांश हर्षवर्धनगौडानांश सनातनगोत्रस्य सिद्धार्थनांश प्रियदर्शनांश शोभाराणांश सहकुटुम्बानां मोदनगोत्रस्य रामगोपालरेड्डिनांश श्रावणांश गोवर्धनरेड्डिनांश वैद्यलक्ष्मीनांश सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनांश वाराणसीनांश महेशांश प्रत्युषानांश सहकुटुम्बानां कोमनगोत्रस्य अच्युतरेड्डिनांश पद्मनांश राजेशरेड्डिनांश अमरनांश सहकुटुम्बानां पेदवालगोत्रस्य रविशङ्करनांश रमेणांश उमामहेश्वराणांश विजयलक्ष्मीनांश सहकुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनांश निर्माणांश विजित्रांश सहकुटुम्बानां भारद्वाजगोत्रस्य मदनारायणांश निखिलानांश सहकुटुम्बानां कश्यपगोत्रस्य रमादेवीनांश मनोजनांश सूर्यरामांश सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पुल्लमराजु शर्मानांश मीनाक्षिदेवनांश तेजस्विनांश सहकुटुम्बानां टंगुडुरुभद्रस्य सन्तोष रेड्डिनांश उषश्रीणांश हंसिनी रेड्डिनांश प्रचेत रेड्डिनांश सहकुटुम्बानां कौण्डिन्यगोत्रस्य वसन्तगौडानांश साई ज्योतिनांश दीपांशगौडांश दक्षिणांश आरुषांश दक्षिणांश सहकुटुम्बानां मुनुगोलगोत्रस्य वीरप्रवीण रेड्डिनांश चैतन्यनांश आरुषांश निर्माणांश सहकुटुम्बानां शिवगोत्रस्य सेन्थिल्कुमारनांश स्टेल्लानांश सूर्यकुमारनांश कार्तिकेयनांश सहकुटुम्बानां नागेन्द्रमहाशिवगोत्रस्य रञ्जित्कुमारनांश मनीषनांश रेणुकानांश धीर्नांश ध्रुवनांश गौतमकुमारनांश सहकुटुम्बानां गौतमगोत्रस्य फणिकुमारनांश सौजन्यनांश वेङ्कटनागरदेशांश सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनांश सुरेखानांश शिवरामकृष्णप्रसादांश बालाजीप्रसाद कलावतीनांश सहकुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटनारायणवर्मणांश भानुनांश सृजन्वर्मणांश लक्ष्मीसुधीनांश अय्यानांश सहकुटुम्बानां वरिष्ठगोत्रस्य वेङ्कटसोमराजनांश शिल्पानांश ध्यानांश सर्जनांश सहकुटुम्बानां मुडावतगोत्रस्य महेशांश शारदानांश सुमनांश मीनाक्षांश सहकुटुम्बानां तिरुमङ्गलगोत्रस्य वेङ्कटकृष्णमूर्तिनांश वीरवाणांश दाक्षांश हिमवेन्द्रांश सहकुटुम्बानां श्रीवत्सलगोत्रस्य जगन्मोहनांश भावनांश साई मानसानांश आरतीनांश सहकुटुम्बानां राजनगोत्रस्य श्रीकल्याणसुधाराणांश श्रीवैष्णव सहकुटुम्बानां रेणुगोत्रस्य अश्विनरेड्डिनांश पावनांश टीनारेड्डिनांश तेजाश्रीनांश सहकुटुम्बानां पीतलगोत्रस्य राकेशांश सहकुटुम्बानां कोणालगोत्रस्य दुर्गाप्रसादांश सुब्बलक्ष्मणांश यशवंत वेङ्कट श्री साई कुमारांश शंकर गौरीप्रियाणांश सहकुटुम्बानां सुवर्णगोत्रस्य अग्निमित्राणांश श्रुतीनांश आरुषांश ज्ञानेश्वरांश रत्नमानांश सहकुटुम्बानां परिगोत्रस्य अरुणकुमारांश बबितानांश गुणाद्यानांश गुणवर्धनांश सहकुटुम्बानां परिगोत्रस्य अरुणकुमार सत्यस्वप्नांश सुदेक्षांश सुवंशिकानांश चन्द्रकलानां सहकुटुम्बानां चेरुकुलगोत्रस्य मोहन रेड्डिनांश सुचितानांश श्रीलवनीनांश श्रीलक्ष्मणांश राधारेड्डिनांश सहकुटुम्बानां कमण्डलगोत्रस्य रङ्गेगौडानांश मङ्गम्मानांश साईरामगौडानांश तुलसीनांश सहकुटुम्बानां शनिशट्टगोत्रस्य वेङ्कटगुरुचरण कार्तिकनांश मधुरिमानांश महालक्ष्मी साईधृतीनांश श्रीनिवास श्रीनिवासनांश सत्यवतीनांश सहकुटुम्बानां काप्रवेणगोत्रस्य राधेनांश अंजमानांश कृष्णानांश गङ्गमानांश सहकुटुम्बानां श्रीकान्तांश मनोज्योतिनांश सहकुटुम्बानां पथिकानागोत्रस्य राधाकृष्णांश ममतानांश दीपकांश वैष्णवांश वेङ्कटरामांश लीलानांश सहकुटुम्बानां धनकुलगोत्रस्य राधामूर्तिनांश सुशीलांश दिनेशकुमारांश पारायणांश हिरणांश सहकुटुम्बानां बुधनकुलगोत्रस्य रजित्कुमारांश प्रियाङ्कनांश अव्यानांश आर्यनांश सहकुटुम्बानां धनञ्जयगोत्रस्य रामसोमेश्वरांश सुजातानांश सहकुटुम्बानां बुद्धनकुलब्रह्मसूत्रस्य शिवकुमारांश भवानीनांश विवेककुमारांश श्रुतीनांश सहकुटुम्बानां पुनर्गोत्रस्य कोटेश्वरांश शेषवंश वेङ्कटेशनांश सहकुटुम्बानां पशुलेगोत्रस्य श्रीकान्तांश ममतानांश श्रेयानांश मुकुन्दांश अनुराधानांश सहकुटुम्बानां शिवगोत्रस्य साईकांश हेमवर्धनांश पद्मांश शैलजानांश सहकुटुम्बानां श्री भगवदाग्ने भवद्रुदासन्यां सायं श्री देवी वसुदेवता पूजां च करिष्ये। ॐ ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणमस्यं जयमातृ ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थं अक्षतं समर्पयामि पादयोः पादिमक्षं हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्ध आचमयं शुद्धोदकस्नानशुद्ध आचमनरूपेण श्रीमातृ नमः। वस्त्रयुग्मार्थं पुष्पं समर्पयामि श्रीमातृ नमः। यज्ञोपवीतार्थम् अलङ्करणार्थं पुष्पं समर्पयामि श्रीमातृ नमः। नानाविध परिमलपत्रपुष्पपूजां करिष्ये। ॐ ॐ ॐ प्रकृते नमः, विकृते नमः, विद्याय नमः, श्रद्धाय नमः, विभूते नमः, सुरभ्ये नमः, पवार्तिकाय नमः, वाचे नमः, पद्माय नमः, पद्माय नमः, सुजये नमः, स्वाहाय नमः, सुधाय नमः, सुधाय नमः, अन्याय नमः, हिरण्मयाय नमः, लक्ष्म्यै नमः, नित्यपुष्टाय नमः, विभावर्त्यै नमः। आदित्य नमः, दित्य नमः, दीप्त्याय नमः, वसुधाय नमः, वर्धन्याय कमलाय नमः, कान्ताय नमः, कामाक्षाय नमः, क्रोधसम्भवाय नमः, अनुग्रहप्रदाय नमः, बुद्धये नमः, नगाय नमः, शोकाय नमः, हरिवल्लभाय नमः, मृदाय नमः, दीप्ताय नमः, तुष्टाय नमः, दारिद्र्यनाशिन्याय नमः, प्रीतिपुष्करण्याय नमः, शान्ताय शुक्लम् आल्याभरण श्रिये नमः, भास्कराय नमः, फलारोहण्याय शून्यवसुन्धरामुदाराङ्गाय नमः, हरण्ये नमः, हेममालिन्ये धनदाने गत्ये नमः, सिद्धये नमः, श्रेण सौम्य नृपवेश्वरानन्दमहालक्ष्मी वसुप्रदाय नमः, हिरण्यप्रागानन्दमदधनेन्द्रिय मङ्गलदेवी विष्णुवाक्यसरसितं नारायण समाश्रिताय नमः, दारिद्र्यरञ्जन्य सर्वभद्र वारण्य नमः, दुर्गाय नमः, महाकाल्य ब्रह्मा विष्णुस्वात्माय नमः, त्रिकालज्ञान सम्पन्नाय नमः, भुवनेश्वर्याय नमः, ॐ श्रीमात्रे नमः, नानाविध परिमलपत्रपुष्पपूजां च कुङ्कुमार्चनं समर्पयामि। ॐ केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, श्रीकृष्णाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, अलोकिताय नमः, नरसिंहाय नमः, अच्युताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्ण श्रीकृष्णपरब्रह्मणे नमः, श्रीमात्रे नमः, नानाविध परिमलपत्रपुष्पपूजां च कुङ्कुमार्चनं समर्पयामि। धूपम् ॐ वनस्पतिरे नमः। साक्षात्तु दीपं दर्शयामि। ओं नैवेद्यम् ओं भूर्भुवस्वः ओं भूर्भुवस्वः लक्ष्यविद्रोधेयं अर्घो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं दर्शेन परिसमाप्तं सोमाद्यं मध्ये मध्ये पाणिजलं मस्तदक्षजं पाददक्षिणं आसने समर्पयामि। ओं श्रीमात्रे नमः। कर्पूरनीराजनम्। मन्त्रपुष्पम् ॐ राजाधिराजाय पतये राहिणे नमो वयं मयि श्रवणाय कुर्महे तमेङ्कामाङ्कामकामाय मशङ्गामेश्वरो वै श्रवणो तदतो कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोगमन्तः भूतेषु गुहाय विश्वमतिशत्वं यज्ञस्वं बहिर्कारस्वं विष्णुत्वं ब्रह्मत्वं प्रजापतिवन्दाभोज्यदेवसम्मतं नारायणाय विद्महे वसुदेवाय धीमहि तन्नो विष्णुर्विद्यां ब्रह्माय ब्रह्मं ब्रह्माय शिवमे सदाशिवं वेदस्वरं मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरे पूजितं या देवी परिपूर्णं तस्मिन् देवाहन षोडशोपचारपूजां च कुङ्कुमार्चनं समर्पयामि। ।